नमस्कारः सुप्रभातम्। काण्टाक्ट् टीचर् निमित्तं पत्रद्वयं भवति। प्रथमपत्रे सामान्यविषयाः भवन्ति, किन्तु द्वितीयपत्रे संस्कृतम् अथवा हिन्दी एवं पत्रद्वयं भवति। तत्र वयं क्लासिकल् टीचर् संस्कृत निमित्तं संस्कृतविषयम् अत्र चर्चां कुर्मः। तर्हि द्वितीयपत्रस्य प्रथम अन्वितिः भवति संस्कृतशिक्षणं, संस्कृतशिक्षणस्य उद्देश्यं, महत्त्वम् इत्यादि विषये सम्प्रति अस्माकं चर्चा अत्र भविष्यति। पूर्वमेव उक्तवान् अहं, प्रतिदिनम् अत्र अस्माकं कक्षाद्वयं भवति। प्रातःकाले संस्कृतविषयाः, सायङ्काले अन्यविषयाः, सामान्यविषयाः यथा रीजनिङ्ग् भवतु, जनरल् नालेज् भवतु। अतः अद्य भवन्तः सायङ्काले 7 सिद्धाः भवन्तु। सायं 7 भवन्तः प्रथमपत्रस्य रीजनिङ्ग् इति विषयस्य एकं पत्रम् आलोचनां कुर्मः। तर्हि सम्प्रति प्रारम्भं कुर्मः। संस्कृतशिक्षणस्य उद्देश्यं, महत्त्वं पुनश्च इत्यादि विषये चर्चां कुर्मः। प्रथमपत्रे एव अस्ति संस्कृतशिक्षणं, प्रथम अन्वितिः भवति संस्कृतशिक्षणम्। अत्र के विषयाः सन्ति सामान्यरूपेण पश्यामः। अद्य वयं पठामः संस्कृतशिक्षणस्य सामान्यं, महत्त्वम्, उद्देश्यं च। पुनश्च अग्रिमदिवसे पठामः माध्यमिकस्तरे संस्कृतशिक्षायाः महत्त्वं। तदनन्तरं पुनश्च अन्यस्मिन् दिने अपि संस्कृतशिक्षायाः सुगमकौशलं यथा श्रवणं, वाचनं, पठनं, लेखनम् आदि विषये चर्चां कुर्मः। तर्हि विलम्बं मा कृत्वा प्रारम्भं कुर्मः। संस्कृतशिक्षणस्य महत्त्वं विषये प्रारम्भिकसमये जानीमः। संस्कृतशिक्षणस्य किं महत्त्वम् अस्ति एतस्मिन् विषये सामान्यरूपेण चर्चां कुर्मः। वयं सर्वे जानीमः एव संस्कृतपाठनस्य किं महत्त्वम् अस्ति, काः समस्याः सन्ति इत्यादि विषये। तथापि एकवारम् अहं सिंहावलोकनं कृत्वा पुनश्च संस्कृतशिक्षणस्य उद्देश्यं प्रति गच्छामि। प्रारम्भिकसमये महत्त्वम् अस्ति। संस्कृतभाषा भारतीयभाषाणां जननी अस्ति। अतः वयं संस्कृतं पाठयामः विद्यालयस्तरे, बालाः अपि विद्यालयस्तरे अथवा महाविद्यालयस्तरे अपि पठन्ति। यतोहि एषा भाषा भारतीयभाषाणां जननी भवति। या कापि भाषा भवतु भारतीयभाषा, ता ओडिया भवतु, तमिळ् भवतु, तेलुगु भवतु, कन्नड भवतु, या कापि भाषा भवतु, तत्र प्रायतः 80% न्यूनातिन्यूनं शब्दाः संस्कृतभाषातः एव भवन्ति। अतः एषा भारतीयभाषाणां जननी भवति। अतः वयं विद्यालयस्तरे भवतु अथवा महाविद्यालयस्तरे संस्कृतभाषां पाठयामः। अग्रे अन्य कश्चन अंशः अस्ति, वेदाः, पुराणानि, धर्मशास्त्रादि सन्ति। जानीमः एव, ये अस्माकं बहु प्राचीनग्रन्थाः, अत्यन्त उपादेयः ग्रन्थाः, वेदाः, 18 पुराणानि, 4 वेदाः, 18 पुराणानि, धर्मशास्त्र इत्यादि सर्वमेव संस्कृतभाषायाम् एव सन्ति। अतः विद्यालयस्तरे, महाविद्यालयस्तरे प्रत्येकेषु स्तरे वयं संस्कृतं पाठयामः। यतोहि एते महान् अंशाः अस्माकं भारतस्य संस्कृति अत्र निहितम् अस्ति। संस्कृतभाषासाहित्यं व्याकरणादिषु समृद्धम्। अत्रापि संशयः नास्ति। यथा लिखितमस्ति, भाषासाहित्यं यथा भाषायाम् उदाहरणं यदि नयामः चेत् कालिदासस्य रचना भवतु, भासस्य कृतयः भवन्तु, एतेषां यथा रचनाशैली अस्ति तथा इदानीं पर्यन्तं कः अपि तादृशं किमपि रचयितुमपि समर्थः न भवति। काव्यं भवतु, नाटकं भवतु। अतः संस्कृत पुनश्च व्याकरणविषये चर्चां कुर्मः चेत् पाणिन्याः अष्टाध्यायीग्रन्थः भवतु, तत् सम्पूर्णवैज्ञानिकरूपेण एव तत्र सर्वम् अस्ति। अतः संस्कृतभाषासाहित्यव्याकरण इत्यादिकं सुसमृद्धम् अस्ति। अतः अपि वयं संस्कृतं पाठयामः। वैदिक आध्यात्मिकज्ञानादि निहितम् अस्ति। अत्र वैदिकज्ञानं भवतु, आध्यात्मिकज्ञानादि इत्यादिकमपि अत्र निहितम् अस्ति। अतः वयं संस्कृतमपि पाठयामः। एषा अपि एकं महत्त्वं वर्तते। इतोपि अस्ति धर्ममोक्षकामचतुष्टयं भवति। पुरातनकाले एतदेव लक्ष्यमासीत्। धर्ममोक्षकाम इति पुरुषचतुष्टयं साधनार्थमेव संस्कृतशिक्षणं भवति स्म। किन्तु इदानीं तु प्रायतः शिक्षायाः उद्देश्यं, महत्त्वम् इत्यादिकं तु धनोपार्जनाय भवति। कथं छात्राः अधिकं धनं प्राप्स्यन्ति, भविनीकाले ते कथम् उत्तम उद्योगं करिष्यन्ति, तदर्थमेव शिक्षादानं भवति। किन्तु प्राचीनकाले पाठनस्य मुख्यं लक्ष्यं पुनश्च महत्त्वमपि आसीत् पुरुषार्थचतुष्टयं सम्पादनाय एव।
अतः बौद्धिकधार्मिक इत्यादि अपि अत्र निहितम् अस्ति। अग्रे अस्ति संस्कृते एव भारतीयसंस्कृतेः निहितम् अस्ति। अस्माकं संस्कृते एव अस्माकं भारतीयसंस्कृतिः निहितम् अस्ति। संस्कृति इति शब्दस्य अर्थमपि जानन्ति, यतोहि भवन्तः शिक्षका पात्रतापरीक्षां निमित्तम् अर्थात् शिक्षकयोग्यतानिमित्तमपि आगच्छन्ति, अतः संस्कृति इति शब्दस्य अर्थं जानन्ति। एतस्य शब्दस्य व्याख्यानम् अपि अत्र अहं न करोमि। संस्कृति अर्थात् सा भाषा भवतु अथवा नृत्य गीत इत्यादि भवतु, प्रत्येकः अंशः अपि संस्कृते एव निहितम् अस्ति, अतः वयं पाठयामः। अग्रे अस्ति चरित्रनिर्माणाय, यथा उत्तमचरित्र कथम् एकः मानवः प्राप्स्यति तदर्थमपि वयं संस्कृतं पाठयामः। तथा चिन्तनम् अन्यभाषासु न दृश्यते यथा संस्कृते दृश्यते, तदर्थमपि चाणक्यस्य एकं श्लोकमपि सुभाषितम् अपि प्रसिद्धम् अस्ति। मातृवत् वरदारेषु परदभ्याणि लोष्ठवत् आत्मवत् सर्वभूतानि यः पश्यति स पंडितः। एतादृशमपि सुभाषितान्यपि संस्कृतसाहित्ये सन्ति, येन वयं ज्ञातुं पारयामः कीदृशं चरित्रं निर्माणाय संस्कृतं छात्रान् मार्गदर्शयति इति। पुनश्च एषा वैज्ञानिकभाषा अपि अस्ति, अतः अमेरिकादेशे ऋग्वेदस् संगणकाय एषा उत्तमभाषा इति 1986 तमे वर्षे एव तत्र उपस्थापयति। अग्रे पुनः अस्ति इतोपि संस्कृतस्य प्रथमः अनुवादः भवति 1857 तमे ख्रीष्टाब्दे। ऋग्वेदं मार्क्स् मुलर् किं करोति, अनुवादं करोति आङ्ग्लभाषायाम्। एतस्य ऋग्वेदस्य महत्त्वं सर्वे जनाः जानन्तु इति चिन्तयित्वा मार्क्स् मुलर् किं करोति, 1857 तमे ख्रीष्टाब्दे ऋग्वेदस्य अनुवादं करोति। एतत् सर्वे अपि भवन्तः टिप्पणीपुस्तिकामध्ये स्थापयन्तु, अन्यथा स्क्रीन्शाट् अपि स्वीकुर्वन्तु। यतोहि एतस्मात् सन्दर्भात् प्रश्नद्वयं तु निश्चयेन भवति। संस्कृतसाहित्यपाठनस्य महत्त्वं किम् अस्ति, अथवा कदा ऋग्वेदस्य अनुवादम् अभवत्, अथवा कः कृतवान्। इतोपि विल्सन् महोदयः संस्कृतविषये वदति, भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृति तथा। कदाचित् एतदपि वाक्यं पूर्णं करोतु इति प्रश्नः आगच्छति। प्रश्नः एवमपि भवति, कस्य प्रतिष्ठे द्वे संस्कृतं संस्कृति तथा। तत्र वयं भारतस्य अथवा एतत् सुभाषितं कः उक्तवान् इति पृच्छेत्, तत्र वयं विल्सन् अपि लेखितुम् अर्हामः। 1785 मिते वर्षे गीतायाः आङ्ग्ल अनुवादः चार्ल्स् विल्किन्स् महोदयः करोति। श्रीमद्भगवद्गीतायाः अनुवादं 1785 तमे वर्षे। तथैव संस्कृतस्य इतोपि महत्त्वम् अस्ति, जर्मन् भाषायाम् अपि संस्कृतशब्दाः निहिताः सन्ति। तत्र यथा अस्माकं नामन् शब्दः अस्ति, तत्र नामिन् इति शब्दनाम्ना अपि परिचितः भवति। अतः जर्मनी प्रदेशे अपि बहवः विश्वविद्यालयाः सन्ति, यत्र संस्कृतस्य पाठनं भवति। यतोहि भवन्तः प्रायः संस्कृतस्य महत्त्वविषये जानन्ति। विद्यालयस्तरे किमर्थं वयं पाठयामः संस्कृतं, एतस्य उद्देश्यं किम् अस्ति, एतस्मिन् विषये सम्प्रति अहम् अत्र सामान्यरूपेण वदामि। ततः पूर्वं पश्यामः विद्यालयस्तरे काः समस्याः सन्ति संस्कृतपाठनाय, पुनश्च तासां समस्यानां कथं वयं समाधानं कुर्मः तस्मिन् विषये सामान्यरूपेण चर्चा कुर्मः। विद्यालयस्तरे कुशल प्रशिक्षितशिक्षकाणाम् अभावः अस्ति। प्रायतः इदानीं तु विद्यालये तथा समस्या नास्ति। इदानीं तु प्रायः प्रशिक्षिताः शिक्षकाः सन्ति, किन्तु ते अपि स्वस्य दायित्वं सम्यक् रूपेण न निर्वहन्ति। यस्मात् कारणात् विद्यालयस्तरे संस्कृतस्य स्थितिः दिनं दिनं समस्यां प्रति एव गच्छति। यदि कुशलप्रशिक्षिताः शिक्षकाः विद्यालयस्तरे भवन्ति चेत् संस्कृतस्य अपि उन्नतिः भवितुम् अर्हति। संस्कृतपाठशालासु दृश्यश्रव्य उपकरणानाम् अभावः अस्ति। दृश्यश्रव्य उपकरणानां विषये जानन्ति एव भवन्तः। दृश्य अर्थात् येन वयं पश्यामः, श्रव्य अर्थात् येन वयं शृणुमः। अतः तादृशानाम् उपकरणानाम् अपि संस्कृतपाठशालासु संस्कृतशिक्षणक्षेत्रे तथा व्यवहारः न भवति, अभावः अस्ति। तदर्थम् अपि एषा अपि एका समस्या अस्ति, येन कारणात् संस्कृतं पठितुम् अपि छात्राः तथा आग्रहं न प्रदर्शयन्ति। यथा विज्ञानं पाठयन्ति, विज्ञानप्रयोगशाला भवति, तथैव संस्कृतनिमित्तं स्वतन्त्रं किमपि नास्ति। यस्मात् कारणात् अपि छात्राः तथा अभिरुचिं न प्रदर्शयन्ति संस्कृतं पठितुं। प्रशिक्षणमहाविद्यालयेषु आधुनिक उपकरणानाम् अभावः अस्ति। अहमपि गतवर्षे एव प्रशिक्षणमहाविद्यालयात् आगतवान्, तत्रापि अहम् अनुभूतवान् यथा आधुनिक उपकरणानां तत्रापि अभावः अस्ति।
प्रत्येक संस्कृतप्रशिक्षणमहाविद्यालयेषु अपि एषा समस्या अस्ति। तत्र यथा आधुनिक प्रशिक्षणमहाविद्यालये शिक्षकप्रशिक्षणमहाविद्यालये उपकरणानि भवन्ति, तत्र यथा व्यवस्थाः सन्ति तथा व्यवस्था संस्कृतमहाविद्यालयेषु नास्ति। यस्मात् कारणात् अपि संस्कृतशिक्षाक्षेत्रे एतादृशी समस्या दृश्यते। अग्रिमः अस्ति संस्कृतपाठ्यक्रमः। अत्र पाठ अपि अभवत्, पाठ्य इति यकारस्य लोपः जातः। पाठ्यक्रमः वैज्ञानिकदृष्ट्या अपेक्षितः अस्ति। यथा जनाः वैज्ञानिकदृष्ट्या पश्यन्ति तथैव अपि संस्कृतपाठ्यक्रमः नास्ति। तत्र केवलं 7-8 सुभाषितानि भवन्ति, तेषां जीवने प्रयोगः कथं करणीयः इत्यादि विषये अपि शिक्षकः न बोधयति। काश्चन कथाः भवन्ति, तेषाम् उपयोगः कथमपि विद्यालयस्तरे स्वस्य जीवने भविष्यति तस्मिन् विषये अपि न वदति। अतः एतेषु विषयेषु अपि अस्माकं ध्यानं दातव्यम्। जीविकोपार्जनाय पन्था सुगमः नास्ति। यः कोऽपि संस्कृतं पठति अन्ते सः शिक्षकं भवति इति कश्चन पुरातनं चिन्तनमेव जनानां मनसि अस्ति। अतः जीविका उपार्जनाय अपि सुगमः कौशलः नास्ति। अस्मात् कारणात् छात्राः संस्कृतं न पठन्ति। अनिवार्य संस्कृतशिक्षणस्य अभावः अस्ति। कुत्रापि नास्ति एषः नियमः कस्मिंश्चित् सर्वकारीयस्तरे यत् 10वीं अथवा 12वीं कक्षापर्यन्तं संस्कृतम् अनिवार्यम् इति। अनिवार्यं शिक्षणस्य अपि अभावः अस्ति। अस्मात् कारणात् संस्कृतक्षेत्रे एका महती समस्या दृश्यते। सर्वकारस्य अपि संस्कृतशिक्षणक्षेत्रे उदासीनता अस्ति। यथा सर्वकारः आङ्ग्लभाषा भवतु, मातृभाषा भवतु, अन्यविषयं प्रति अभिरुचिं दर्शयति, तथा संस्कृतक्षेत्रे रुचिं न दर्शयति। यस्मात् कारणात् अपि संस्कृतशिक्षाक्षेत्रे अपि जनानाम् आग्रहः न आगच्छति। इदानीं वयम् एते तु आसन् एव संस्कृतशिक्षणक्षेत्रे काश्चन समस्याः पुनश्च तासां समाधानं विषये वयं चर्चां कृतवन्तः। इदानीं पश्यामः उद्देश्यं किम् अस्ति संस्कृतशिक्षणस्य, अथवा शिक्षणस्य उद्देश्यं किं भवति। उद्देश्यं तु प्रायः समानम् अस्ति, संस्कृतं भवतु अथवा अन्य कापि भाषा भवतु। प्रत्येकस्य विषयस्य उद्देश्यं तु समानमेव भवति। किन्तु संस्कृतशिक्षणस्य उद्देश्यं ज्ञानात् पूर्वं शिक्षणस्य किम् उद्देश्यम् अस्ति तस्मिन् विषये सामान्य चर्चां कृत्वा अग्रे गच्छामः। उद्देश्यं किम् अस्ति, प्रारम्भिकसमये उद्देश्यपदः कथं सृष्टिः भवति पश्यामः। उत् उपसर्गपूर्वात् दिस् धातुः कर्मणि इण्यात् प्रत्यये उद्देश्यम् इति शब्दः निष्पन्नः भवति। यस्य अर्थः भवति, उद्देश्य अर्थस्य अर्थं पश्यन्तु, दिशानिर्देशकरणम् इति। पुनश्च दिशां एतत् किं करोति, दिशां दर्शयति, लक्ष्यं प्रति प्रेरयति च। दिशां निर्देशीकरणम् अर्थात् दिशां दर्शयति, मार्गं दर्शयति, पुनश्च कथं सः सफलतां प्राप्स्यति तदर्थम् अपि सः प्रेरयति। एतदेव उद्देश्यम् इति शब्दस्य अर्थं भवति। अस्तु, अग्रे पश्यामः संस्कृतशिक्षणस्य किम् उद्देश्यम् अस्ति, अथवा शिक्षणस्य किम् उद्देश्यं भवति। शिक्षणस्य त्रयः एव उद्देश्याः भवन्ति। यथा अत्रापि मुख्यत्रयः बिन्दवः भवन्ति। दिशा, व्यवस्थितपरिवर्तनं, क्रियाकरणम् इति। दिशा अर्थात् भवति लक्ष्यं। प्रारम्भिके समये लक्ष्यम् अस्माकं निर्धारणं भवति। अनन्तरम् आवश्यकता व्यवस्थां वयं कुर्मः। ये कापि व्यवस्था आवश्यकी तां व्यवस्थां वयं कुर्मः, अनन्तरं कार्यं कुर्मः। एकं लघु उदाहरणम् अत्र अहं स्थापयित्वा अग्रे गच्छामि। दिशा अर्थात् भवति लक्ष्यम्। अहं पुरीमन्दिरं गन्तुम् इच्छामि, एतत् मम किं भवति, दिशा अर्थात् लक्ष्यं भवति। तथैव अहं किं करोमि, आवश्यकपरिवर्तनं करोमि। अहं पुरीमन्दिरं गन्तुम् इच्छामि, अतः प्रतिदिनम् अहं 7 उत्तिष्ठामि। यस्मिन् दिवसे अहं पुरीं गन्तुम् इच्छामि तदा अहं 5 उत्तिष्ठामि, चिटिकां करोमि, स्नानं करोमि, एतत् सर्वम् अहं समापयामि। अनन्तरं तदनुगुणम् अहं पुरीं गन्तुं व्यवस्थां करोमि, अतः कार्यं प्रारम्भं करोमि। अतः प्रारम्भिकसमये मम किम् आसीत्, दिशा अर्थात् लक्ष्यम् अहं निर्धारणं करोमि, तदनुगुणं व्यवस्थां करोमि, पुरीगमनाय सज्जीं करोमि, किं पुरीमन्दिरम् अहं नेष्यामि, तानि द्रव्याणि अपि अहं सङ्ग्रहं करोमि, अनन्तरं कार्यं करोमि। प्रत्येकस्य कार्यस्य लक्ष्यत्रयं, तथैव शिक्षणस्य अपि किम् उद्देश्यत्रयं भवति, दिशा, व्यवस्थितपरिवर्तनं, क्रिया। अतः यदा कदापि वयं कार्यं कुर्मः, वयं सम्यक् रूपेण विचिन्त्य विवेकमाध्यमेन एव कार्यं करणीयम्। संस्कृतशिक्षणस्य उद्देश्यानां निर्धारणसमये 3 ध्येयपक्षाः सन्ति। एतत् केवलं संस्कृतशिक्षणस्य इति न, केवलं संस्कृतशिक्षणम् इति न, प्रत्येकविषये यदा वयं पाठयामः तत्र
मुख्यः त्रयः बिन्दवः सन्ति यत् अस्माकं लक्ष्यं भवति। यदा कदापि वयं यत् किमपि विषयं पाठयामः तदर्थं त्रयः मुख्यबिन्दवः सन्ति, मुख्यत्रयम् उद्देश्यं भवति। एकं भवति ज्ञानात्मकपक्षः, भावात्मकपक्षः, मनोगत्यात्मकपक्षः। यदापि वयं छात्रान् पाठयामः अस्माकं मुख्यलक्ष्यत्रयं भवति। एतत् भवति ज्ञानात्मकपक्षः, भावात्मकपक्षः, पुनश्च अस्ति मनोगत्यात्मकपक्षः इति। ज्ञानात्मकपक्षे वयं छात्राणां ज्ञानक्षेत्रे कथं तेषां बुद्धिः भविष्यति तस्मिन् विषये चर्चां कुर्मः। भावात्मकपक्षे ते कथं प्रभावशाली भविष्यन्ति, तेषां प्रभावः कथं समाजे भविष्यति, अस्माकं पाठनम् अपि तेषाम् उपरि कथं प्रभावं पातयिष्यति। पुनश्च मनोगत्यात्मकपक्षे प्रेरणाप्रदानविषये एव अधिकं महत्त्वं भवति। एतस्मिन् विषये एतेषु त्रिषु उद्देश्यविषये एव बेञ्जामिन् ब्लूम् महोदय प्रारम्भिकसमये स्वस्य मतम् उपस्थापयति। अत्र स्थानं नास्ति तथापि अहम् अत्र प्रयासं करोमि। तस्य नाम अस्ति बेञ्जामिन् ब्लूम् इति। कदाचित् परीक्षासु अपि आगमिष्यति ब्लूम् महोदयस्य उद्देश्यत्रयं विषये वदतु इति, अथवा ब्लूम् थियोरी इति आगच्छति। अतः एतस्मिन् विषये बेञ्जामिन् ब्लूम् महोदय एव सर्वप्रथमे एव स्वस्य मतं प्रकाशयति। ब्लूम् महोदयस्य मतानुसारं शिक्षणस्य मुख्यत्रयः उद्देश्यं भवति ज्ञानात्मकपक्षः, भावात्मकपक्षः, मनोगत्यात्मकपक्षः। एते त्रयः बिन्दवानां किं महत्त्वम् अस्ति, पुनश्च एतेषां प्रयोगः शिक्षाक्षेत्रे कथं भवति इत्यादि सर्वेषु विषयेषु वयं पुनः एव अग्रिमसत्रे एव चर्चां कुर्मः। यत्र जानीमः ज्ञानात्मकपक्षे कानि सोपानानि सन्ति, ज्ञानात्मकपक्षस्य किम् उद्देश्यम् अस्ति, ज्ञानात्मकपक्षे इत्युक्ते किम् इत्यादि विषये वयम् अग्रिमसत्रे एव चर्चां कुर्मः। तावत्पर्यन्तम् अहं विरमामि, पुनः मिलामः। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरं। धन्यवादः।